ಶ್ರೀಮದ್ ಭಾಗವತ ದಶಮಸ್ಕಂಧ ಗೋಪಿಗೀತ ಸಂಸ್ಕೃತ ಸಾಹಿತ್ಯದ ಮಧುರ ಭಾವಗೀತೆಗಳಲ್ಲಿ ಒಂದು ಗೋಪಿಗೀತ ಭಕ್ತಿ ಭಕ್ತಿಭಾವ ಆರ್ಥತೆಯಿಂದ ತುಂಬಿ ಶ್ರೀಕೃಷ್ಣ ದರ್ಶನ ಲಾಲಸೆಯಾಗಿ ರೋದನ ಎಂಬ ವೈಶಿಷ್ಟ್ಯಪೂರ್ಣ ಭಕ್ತಿಗೀತವಾಗಿ ಹೊರಹೊಮ್ಮಿದೆ രുരുദുഹു സുസ്വരം രാജൻ രുരുദുഹു താസാം കൃഷ്ണദർശനലാളസുസ്വരം രുരുദു താസം ആവിഭൂത്ത് ശൗരി സ്മയമാനമുഖാബുജീന യഥാശക്തി ഈഗ ഹോണം जयति तेऽधिकं जन्मना व्रजः श्रयत इन्दिरा साधु तत्र हि दयितदृश्यतां त्वादिदृक्षतां त्वयि धृता सवस्त्वा वीरयोषिताम् निजजनस्मयध्वंसनस्मित भज सखे भवे किङ्करिस्म नो जलरुहाननं चारुदर्शयन् शरदुदाशये साधुजातस श्रीमूषादृशा सुरतनाथ ते अशुल्कदा वरद निघ्नत निह किंवध विषजलाशया व्यालराक्षुतानला वृषमयाद्भया विश्वतो मुखा वृषभ वृषभते वयं रक्षिताहु ನ ಲು ಗೋಪಿ ನಂದನೋ ಭಖಿಲ ದೇಹೀನಾ ವಿಖನ ಸಾರ್ಚಿತೋ ವಿಶ್ವಗುಪ್ತ ಸಖೌ ದೈವಾನ್ ಸತ್ವತಂಕೂಲೇ विरचिताभयं वृष्णिवर्यते शरणमियुषां संसृतेर्भयात् करसरोरुहं कान्तकामदं शिरसि देहिनः श्रीकरग्रहं प्रणतदेहिनां पापकर्षणं तृणचरानुगम श्रीनकेत फणिफणा ते पदाबुज कृणुकुचेशु्र मधुरया गिरा वलगुवाख्य बुधमनुज्ञया पुष्क विधिरी मीर मुह्यती अधर सीधुना प्यायस्व तव कथा तप्तजीवनम कविड़ि कलम शापह श्रवणमंगलम श्रीमदात भुवि गृह्णन्ति ते भूरिदा जनाः प्रहसितं प्रिया विहरणं च ते ध्यानमङ्गलम् रहसि संविदो या हृदि स्पृशः मनः क्षोभयन्ति ಚಲಸಿತ್ವ್ರಜಾತ್ ಚಾರಯನ್ ಪಶೂನ್ ನಳಿನ್ಸುಂದರತೆ ಪದ ಶಿಲತೃಣ ಸೀದತೀತಿ ನಾ ಕಲೀಲಾ ಮನಃ ಕಾಂತಗತಿ ದಿನ್ ಪರೀಕ್ಷೆ ನೀಲಕುಂತಲೈ ವನರುಹಾನನ बिभ्रदावृतं वनरजस्वलं दर्शयन्मुहुः मनसिनस्मरं न वीरयच्छसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं शन्तमुचते रमणनस्तनेःष्वर्पयाधिहन् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागविस्मारणं नृणां वितरवीरनस्ते धरामृतम् अटति यत् भवान् अन्हिकाननम् त्रुटिर्युगायते त्वामपश्यताम् कुटिलकुंतलम् श्रीमुखंचते जडवदिक्षताम् पक्ष्मनुद्रुशाम् पतिसुतान्वयान् भ्रातृबांधवान् अतिविलंघ्यते हेच्चुतागताः गतिविदस्तवोद्गीतमोहिताः कितवयोषितः कस्त्यजेन्निषि रहसि संविदं हृच्छयोदयं प्रहसिताननं प्रेमवीक्षणं बृहदूरश्रियो वीरवीक्षते मुहुर्तिस्पृहा मुह्यते मनः व्रजवनौकसां व्यक्तिरङ्गते वृजिनहन्त्र्यलम् विश्वमङ्गलम् भज मनाचनस्त्वत्स्पृहात्मनां स्वजन हृद्रुजां यन्निषूदनम् श्रीशुक उवाच इति गोप्यः प्रगायन्त्यः प्रलपन्त्यश्च चित्रधा रुरुदुः सुस्वरं राजन् कृष्णदर्शनलालसाः तासाम् आविरभूच्छौरिः स्मयमान पीताम्बरधरसृग्वी पीताम्बरधरस्रग्वी मन्मथः इति श्रीमद्भागवते दशमस्कंधे गोपीगीतं सम्पूर्णं श्रीकृष्णार्पणमस्तु